ॐ शतमानं भवति भवति शतमानगुं शतमानं भवति शतायुर्भवति शतमानगुं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुर्भवति शतायुः पुरुषः शतायुर्भवति शतायुः पुरुषः शतायुः पुरुषः शतायुः पुरुषः शतेन्द्रियः पुरुषः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शतायुः पुरुषः शतेन्द्रियः पुरुषः शतेन्द्रिय आयुष्यायुष शतेन्द्रियः पुरुषः शतेन्द्रिय आयुषी शतेन्द्रिय आयुष शतेन्द्रिय आयुष्येवैवायुष शतेन्द्रिय आयुष्येव शतेन्द्रिय इति शता इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्येवेन्द्रिये एवेन्द्रिय इन्द्रिय एवैवेन्द्रिये प्रतीन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिये प्रतीन्द्रिय इन्द्रिये प्रतिष्ठति प्रतीन्द्रिय इन्द्रिये प्रतिष्ठति तिष्ठति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ॐ।